सिक्स्त् दशकम्। एवं चतुर्दशजगन्मयतां गतस्य पातालमीश तव पादतलं वदन्ति पादोर्ध्वदेशमपि देव रसातलं ते गुल्फद्वयं खलु महातलम् अद्भुतात्मा जङ्घे तलातलम् अथो सुतलं न जानु किञ्चोर्भागयुगलं वितलातले द्वे क्षोणीतलं जघनम् अम्बरमङ्गनाभिः वक्षश्च शक्रनिलयः तव चक्रपाणे ग्रीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैः अपि अन्यैः निबद्ध वपुषे भगवन् नमस्ते तद्ब्रह्मरन्ध्रपदमेश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलं द्रुहिणस्य गेहं पक्ष्माणि रात्रि दिवसौ सविता च नेत्रे निःशेषविश्वरचना च कटाक्षमोक्षः कर्णो दिशो अश्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन् आधरोत्तरोष्टौ तारागणाश्च रदनाः शमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरो जिह्वाजलं वचनमीश शकुन्तपङ्क्तिः सिद्धादयः स्वरगणा मुखरन्ध्रमग्निः देवाभुजाः स्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनःसुधांशुः अव्यक्तमेव हृदयाम्बुजम् अम्बुजाक्ष कुक्षिः समुद्रनिवः वसनं तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पदयोः नखास्ते हस्त्युष्ट्रसैन्धवमुखागमनं तु कालः विप्रादिवर्णभवनं वदनाब्जबाहु चारूरु युग्मचरणं कर्णाम्बुदेते संसारचक्रमयि चक्रधर क्रियाः ते वीर्यं महासुरगणो अस्ति कुलानि शैलाः नाड्यः सरित्समुदयः तरवश्च रोम जीयात् इदं वपुः अनिर्वचनीयमीश सेवेंथ दशकम्। एवं देव चतुर्दशात्मकजगत् रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भम् अखिल त्रैलोक्यजीवात्मकं यो भूत् स्फीतरजो विकारविकसन्
नानासृक्षारसः सोऽयं विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खलु अनवाप्य विश्वविषयं चिन्ताकुलातस्थिवान् तावत्त्वं जगतां पते तप तप इति एवं हि वैहायसीं वाणीमेनम् अशिश्रवः श्रुतिसुखां कुर्वस्तपः प्रेरणाम् कोऽसौ माम् अवदत् पुमान् इति जला पूर्णे जगन्मण्डले दिक्षूद्वीक्ष्य किमपि अनवीक्षितवता वाक्यार्थम् उत्पश्यता दिव्यं वर्षसहस्रमात्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोह साध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दजरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितं विजयते वैकुण्ठरूपं विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामावदातत्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदा दिव्यन्ति दिव्याजनाः तत्ते धाम निरस्त सर्वशमलं वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैः अभिवृता विद्युल्लतातुल्यया विश्वोन्मादन हृद्यगात्रलतया विद्योतिदाशान्तरा त्वत्पादाम्बुजसौरभैक कुतुकाल्लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवा तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीट कडकाद्याकल्पधिप्राकृतिः श्रीवत्साङ्कितमात्थ कौस्तुभमणिच्छायारुणं कारणं विश्वेशां तव रूपम् ऐक्षत विधिः तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानम् उदारमन्दहसित स्यन्दप्रसन्नाननं राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलं षष्ठुस्तुष्टिकरं वपुः तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भ्रमः कमलभूः त्वत्पादपाथोरुहे हर्षावेशवंशवदो निपतितः प्रीत्या कृतार्थी भवान् जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवत् स्वरूपपरम् इति आचष्टतं
त्वां भजे आताम्रे चरणे विनम्रमथ तं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिः बन्धोऽपि सञ्जायते इत्याभाष्यगिरं प्रतोष्य नितरां तच्चित्तगूढः स्वयं शिष्टौ तं समुदैरयः स भगवन् उल्लासयोल्लाघताम्।